నమస్కారం జేపీ ఆంధ్రప్రదేశ్ న్యూస్ కు స్వాగతం. पत्नी रमादेवी नाम्याः सह कुटुम्बानां सर्वेषां क्षेमस्थैर्यवीर्य विषयमय आयुरारोग्यैश्वर्याभिवृद्ध्यर्थं सर्वस्तोमोदिरात्रमुत्तमं जयति श्रियकान्ताय कल्याणनिधये निधयेद्दिनां श्रीवेदगिरिनिवासाय लक्ष्मीनृसिंहाय मङ्गलम्. देवेभ्यो विदधात्यायन् प्रचन्द्रमाः स्थिरतिदीर्घमायुः विद्युन्नया पतन्ते वेदविद्योद्धरन्ते मे अभ्याकाम्यानि महीयते धान्यं धनं पशुं बहुपत्रलाभं शतसंवत्सरं दीर्घमायुः शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति. लक्ष्मीनरसिंह भागं देवेभ्यो विदधात्यायन् विवक्षस्वमायुष्यमारोग्य मारीदाक्षोभामानं महीयते धान्यं धनं शतमानं भवति शतायुः पुरुषः शतेन्द्रिय आयुष्येवेन्द्रिये प्रदान. श्री वेदगिरि लक्ष्मी नृसिंहस्वामिनुग्रहेण सर्वकार्यानुकूलता सिद्धिरस्तु, सर्वराज्याधिकारता सिद्धिरस्तु.